కాదు అందరూ నలుగురు పెట్టుకోవాలా पुराणे उत्तरखंडे श्रीहयग्रीवास्य संवादे श्रीललिता रहस्य नाम सहस्रस्तोत्र कथनं नाम सर्वरोग प्रशमनं सर्वसंप्रवर्तनं निवारणं सर्वज्वरातिशमनं दीर्घायुष्यप्रदायकं पुत्रप्रथमपुत्राणां पुरुषार्थप्रदायकम् इदं विशेषं जपे नित्यं प्रयत्नेन ललितो प्रास्थितत्परः प्रातस्नात्वा विधानेन सन्ध्या कर्मा समाप्य च नमः
नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै या देवी नमो नमः इति रूपेण या कृष्णा वेदव्याप्तं नमस्तस्यै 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 नमो नमः పిల్లలు ఆడుకోవాలి